अभङ्गुरविभूतिर्नस्तरङ्गयतु मङ्गलम्। श्रीमदखिलमहीमण्डलमण्डनधरणीधरमण्डनाकण्डल नाथमुखबोधनिधि वीतिगुणसाभरण सत्त्वनिधि तत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्ण लिङ्गितस्य सीमातिकगुणरामानुजमुनि नामाङ्कित बहुभूमाश्रय सुरधामालय वनरामाय प्रश्रवणधारापूर विभ्रमद सलिल भरभरित महातटाकमण्डितस्य कलिकर्तम मलमर्दन कलितोद्यम विलसद्यम नियमादिम मुनिगण निषेव्यमाण प्रत्यक्षे भवन् निज सलिल नमज्जन समज्जन निखिल पापनाशन पापनाशन तीर्थाध्यासितस्य पुरारिसेवक जराधिपीडित निरार्ति जीवन निरास भूसुर वराति सुन्दर सुराङ्गनारति कराङ्ग सौष्पनोदय दनून पातक महापदामय विकापनोदित सकल भुवन विदित कुमार धाराभि।